सर्वेषां जगतोस्य वेंकटपतेर्विष्णो परां प्रेयसी तद्वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी शिवर्णं जदद्भुजं प्रसन्नवदनं जाये सर्वविघ्नोपश्यन्तये यशस्थिरतवक्ताद्या वारयुज्या प्रजितं विघ्नं निघ्नन्दतं विश्वक्षीणं तमाश्रये ओम श्री गोविंद गोविंद महाविश्वास्य प्रवर्तमानः आर्द्रब्राह्मणः सेतवराकले वैवस्मन्त्रे कलिगे प्रथमपादे जुम्भोदीपे भारतवर्षे व्रतखण्डे मेरोः दक्षिणदिग्भागे आग्नेयप्रदेशे कृष्णाकावेर्यो मध्यदेशे समस्तदेवता ब्राह्मणा हरिहरसन्निधौ अस्मिन्नुत्तमाने व्याहारिका प्रभवादि षष्ठी संवत्सराणां मध्ये स्वर्वर्तिनाम संवत्सरे उत्तरायणे शिशिर ऋतो माघमासे बहुलपक्षे अष्टम्यां अनुराधा नक्षत्रे युक्तायां मंदवासरायुक्तायां राजाराष्ट्र अभिवर्धेद्दं लोकक्षेमाभिवर्धेद्दं अस्य यजमानस्य मी पेरु गोत्रम अनुकोंडि गोत्रस्य नामदेस्य पत्री समेतस्य पुत्रस्य सपुत्रकस्य क्षेम स्थैर्य धैर्य वीर्य विजय हवय आयुः आरोग्य ऐश्वर्य अभिवर्धेद्दं सकलकार्य अनुकूल सिद्धेद्दं श्री पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्य मुखेन अध्यकरिष्ये ओम श्री गोविंद लक्ष्मी रमण गोविंद Ha ha ha!
अश्वयवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यत अग्ने क्रत्वा क्रतो गुम्रलो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः देवासो अजो गंध विश्व सामाप्याज्ञसंतरं यजद्वेराय स्पोषे न समिषामा देमा इमा आपसमो गंध देवे रोषदे त्राय स्वस्वदेत नैनज्ञाहिज्ञासे देवाम्मा आपो अस्मान् मातरा सन्धयन्त घृतनानो घृता पापनन्तो वैष्मज्ञाहिरे प्रम्रवहं देवे उदिदाभ्यस्वचरा बोधये मे दीक्षातपसो हस्तनोराजितां वा शुभाज्ञशग्मां परे दधे भद्रं वर्णं पुष्यन् महेनाम पयो जिवर्चोदा जिवर्चो मेदेहे रुद्रस्य गणेन कासिचक्रुर्दा सिचक्रुः मेदेहे षट्पदर् मापुणातु भाक्पदर् मापुणातु देवो मा सविता पुणात् तच्छद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्याद पवित्रपद पवित्रभूतस्य यत्कामः पुनः तच्छायेयम् आवोः देवासहेमहे वामं प्रायद्यद्वरे आवोः देवास आशिषोः यज्ञिया स्वाहवामहे स्वाहा यज्ञं मनस स्वाहोरोरं दर्शात् स्वाहाद्यावाः पृथिवेभ्या स्वाहा वाता ताराभे आगोहोद्ये प्रयजज्ञये स्वाहा मेधायै मनसज्ञये स्वाहा दीक्षायै तपासज्ञये स्वाहा सरस्वत्ये पोष्णज्ञये स्वाहा आपोः देवे बृहदेर्विश्वशम्भवोद्यावाः पृथिवे उर्वन्तरिक्षा बृहस्पताय हविषाः विधेम स्वाहा विश्वो देवस्य न दुर्मर्तो पुरेतसख्यम् विश्वोः राये शुद्ध्यदिद्युम्नं प्रणेत पुष्यसे स्वाहा ऋक्सामयो शिल्पस्थस्ते वामारभेदे महाबाधम् आस्य यज्ञस्योदृजाः शर्मासि शर्मा मे यच्छ नमस्ते अस्तु मामाजिज्ञासे ऊर्जस्याङ्गिरस्योर्नम्रदा ऊर्जं मे यच्छ सोमस्य निविरासि विष्णो शर्मा शर्म यजमानश्च इन्द्रस्य योनेरसि सुषस्या कृषेष्कृधे उच्छाय स्ववनस्पतवोर्ध्वमापाक्यग्नः सः आस्य यज्ञस्योदृजाः रतङ्ग्रनुतौ रतङ्ग्रनुतौ रतङ्ग्रनुता अग्निर्ब्रह्माग्निर्यज्ञावनस्पतर यज्ञियाः देवेभ्यं मनामहे सुमृलेकामभिष्टाय पर्चोदां विश्वदाय सज्ञ सुतेर्दानो असद्वशे ये देवा मनो जाता मनो युजो दक्षक्रतवः ते नोः वन्दते नः पान्दतेभ्य स्वाहा स्वात्राप्येता भवत यूयमाप अस्माकमन्दरुदरे सुषेवाः
अस्मभ्याम यक्ष्माणमिवा अनाहसस्वजन्द्वदेवेरमृतारुतावृताः क्रियन्ते यज्ञयाः धनोरपोमुञ्जामिनः प्रजाम् अग्नाहोमुच स्वाहा कृता पृथिवीमावेशत पृथिव्या सम्भव अग्नत्वज्ञसुजा गृहे वयज्ञसुमन्दिषेमहे कक्षाः न अप्रायुज्यन् प्रबुधेः नः पुनस्कृधे पुनर्मनः पुनरायोर्मागात् पुनश्चक्षः पुनश्रोत्रम् आगात् पुनः प्राणः पुनरात्मा मागात्वैष्मा नरो अदब्धस्तनूपा अग्निर्मापादुदुरितादबध्यात् त्वमग्नव्रतपासि देवामर्त्येष्व त्वञ्जज्ञेष्वेड्यः राश्वे यत्सोमा भूयो धर देवो नः सवितावसोऽर्दातावश्वदात् येषा ते शुक्रतनोरे तद्वर्चस्तया सम्भवभ्राजं गच्छ ज्वरसि धृता मनसा जुष्टा विष्णवे तस्यास्ते सत्यसा वस प्रसवे धनुयन्द्रमाशयस्वाहा चन्द्रमासि शुक्रमस्य मृतमसि वैश्वदेवमसि सदासि मनासि धीरासि दक्षिणासि क्षत्रियासि यज्ञया सिदितिरस्युभयतस्य वृष्णे सा नः सुप्राः चे सुप्राते चे भव मित्रस्त्वाहा पतिपध्नेताम् भोषा त्वा नः स्वात्तिन्द्राय दक्षाय अनो त्वा माता मन्यता मनो पिता नु भ्राता स गर्भो नु सखासयोध्यः स देवि देवमच्छेन्द्राय सोमम् रुद्रस्त्वावर्तयतु स्वस्ति सोम सखा पुनरेः स्वस्य देतिरस्यादित्यासे रुद्रासे चन्द्रासे बृहस्पतिस्ता सुनरं नातु रुद्रावसुभिराचके अदित्यास्त्वामोर्धन्नाजे घर्मिदे वयजाने पृथिव्याः इलायास्पदमासे घृतवत्स्वाहा अस्मे रामस्वास्मे दे बन्धुः वेरायो अस्मे रायः महावयज्ञरायस्पोषे नवयोष्मतोतो रायः समाख्य देव्या धिया सन्दक्षिणयो रुचक्षसा माम आयुः प्रमोहोषेर्मा अहं तव वीरान्विते यतव देवे सन्दृशे एष ते गायत्रो भागयते मे सोमाय ब्रूता देशते वेष्टो भो भागयते मे सोमाय ब्रूतात् एष ते जागतो भागयते मे सोमाय ब्रूताच्छन्दो मानानाग्न साम्राज्यं गच्छतादिते मे सोमाय ब्रूतात् आस्माकोऽसि शुक्रस्ते ग्रह्याः विचितस्त्वा विचन्वन्तो अभिद्यं देवज्ञसवितारमोऽण्यो अक्कविक्रतुमर्चामि सत्यसवज्ञरत्नधामभिप्रियं मतिं कविम् ऊर्ध्वायस्यामदर्भा अतिद्युदत्सवे मणि हिरण्यपानिरमेत शुक्रदुःकृपा स्वाहा प्रजाभ्यस्त्वा प्रजास्त्वाहा नु प्राणन्तु प्रजास्त्वमानुप्राणेः चन्द्रं त्वा चन्द्रेण क्रीणामि शुक्रज्ञं शुक्रेण अमृतमृतेन षड्मेध गौरस्मेध चन्द्राणि
तपासस्तनोरास प्रजापाध्यर्मा परमेना पशुना क्रेयसे सहस्रपोषं पोषेयम् मित्रो नये हेस्वमित्रध इन्द्रस्योरमादे सदक्षिणम् उषन्नुषन्दग्स्योनस्योनम् स्वानभ्राजा धारे बुम्बारे हस्तसुहस्तकृशान एतेव स्वमक्रयानास्तां रक्षस्वमाबोधभन् परेमज्ञ दुश्चरितात्मादस्त्वामासुचरिते भजा उदायोषास्त्वायुषोदस्थामृताम् अनु प्रतिबन्धामपद्महे स्वत्यजामनेखसम् केन विश्वा परेद्विषो वृणक्ते विन्दते पशु अदित्यास्त्वगस्य दित्यै सदा आसेत् अस्तभ्नाद्यामृषभो अन्तरिक्षममे मे तव रमाणं पृथिव्या आसेदद्विष्वा भुवनानि सम्राट्विश्वेत्तानि परोणस्य व्रतानि वनः शुभ्यन्तरिक्षं तदा न वाजमर्पत्सुपय उश्रियास ऋत्सक्रदं वरो न विक्ष्वग्निं दिवि सौर्यमददात् सोममद्रौ सौर्यस्य चक्षुरारोहाग्नरक्षणकरेण गां यत्रैदशभिर्यसे व्राजमानो विपश्चित पुष्णाये दन्धोर्वाहौ निजेथा मनश्रो हरेरहणौ ब्रह्मचोदनौ स्वस्ति यजमानस्य गृहान् गच्छतं भद्रो मे शुभ्रच वस्वभुवस्पते विश्वान्यभिधामानि मा त्वा परिपरिणो विदन् मा त्वा परिपन्थिनो विदन् मा त्वा मृगा अघायवो विदन् येनो भूत्वा परापदयजमानस्य गृहान् गच्छ तन्नौ सज्ञस्कृतम् नमो मित्रस्य वरुणस्य चक्षसे महोदेवाय तदृतज्ञसपर्यत गोरेदृशे देवजाताय केतवे दिवस्पुत्राय सूर्याय सघृंशत वरोणस्योत्तम्भ नमसि वरोणस्य स्कम्भसर्जने स्थः वरोणस्य रुदसदन्यसि वरोणस्य रुदसद नमसि वरोणस्य रुदसद निमासेद आनि हविषाय जन्दिताते विश्वा परिभूरस्त्व यज्ञम् अयस्थानप्रतरण सुवेरो वीरः प्रचारासो मधुर्या ॐ अन्वाहरतीत्यनु आहरति तत् अन्वाहार्यस्येत्यनु आहार्यस्य
आयुष्मान यज्ञेन प्रतिष्ठामिति प्रतिष्ठां गमेयम् इति आह आयुः एव आत्मन् धत्ते प्रतीति यज्ञेन तिष्ठति दर्श पूर्णमासयो रिति दर्श पूर्णमासयो ओहो अनु उदिति जयति दर्श पूर्णमासाभ्यामिति दर्श पूर्णमासाभ्याम् भ्रातृव्यान् अपेति नुदते वाजवतीभ्यामिति वाजवतीभ्याम् वीति ऊहति अन्नम् वै वाजः अन्नम् एव अवेति रुन्धे द्वाभ्याम् प्रतिष्ठित्य इति प्रतिस्थित्यै यः वै यज्ञस्य द्वौ दोहौ विद्वान् यजते उभयतः
एव यज्ञं दुहे ए पुरस्तात् च उपरिष्टात् च एषः वै अन्यः यज्ञस्य दोहः इडायाम् अन्यः यरिहि होता आयजमानस्य नाम गृह्णीयात् तर्हि ब्रूयात् एति इमाः अग्मन् आशिष इत्याशिषः दोहकामा इति दोहकामाः इति सग्स्तुता इति संस्तुताः एव देवता आह दुहे ए अथो इति उभयतः एव यज्ञं दुहे ए पुरस्तात् च उपरिष्टात् च रोहितेना त्वा अग्निः देवता गमयतु इति आह एते वै देवाश्वा इति देवा अश्वाः यजमानः प्रस्तर इति प्रस्तरः यत् एतैः प्रस्तरमिति प्रस्तरं प्रहरतीति प्रहरति देवाश्वैरिति देव अश्वैः एव यजमानं स्वर्गमिति सुभागं लोकं गमयति वीति ते ए मुञ्चामि रशनाः वीति रश्मीन् इति आह एषः वै अग्नेः विमोक इति विमोकः तेन एव एनं वीति मुञ्चति विष्णोः संयोरिति संयोः अहं देवयज्ययेति देव यज्यया यज्ञेन प्रतिष्ठामिति प्रतिष्ठा गमेयम् इति आह यज्ञः वै विष्णुः यज्ञे एव अन्ततः प्रतीति तिष्ठति सोमस्य अहं देवयज्ययेति देव यज्यया सुरेता इति सुरेताः रेतः धिषीय इति आह सोमः वै रेतोध इति रेतः धाः तेन एव रेतः आत्मन् धत्ते त्वष्टुः अहं देवयज्ययेति देव यज्यया पशूनां रूपं पुषेयम् इति आह त्वष्टा वै पशूनां मिथुनाना रूपकृदिति रूपकृत् तेन एव पशूनां रूपम् आत्मन् धत्ते देवानां पत्नीः अग्निः गृहपतिरिति गृहपतिः यज्ञस्य मिथुनं तयोः अहं देवयज्ययेति देव यज्यया मिथुनेन प्रेति भूयासम् इति आह एतस्मात् वै मिथुनात् प्रजापतिरिति प्रजापतिः मिथुनेन प्रेति अजायत तस्मात् एव यजमानः मिथुनेन प्रेति जायते वेदः असि वित्तिः असि विदेय इति आह वेदेन वै देवाः असुराणां वित्तं वेद्यम् अविन्दन्त तत् वेदस्य वेदत्वमिति वेदत्वं यद्यदिति यत् यत् भ्रातृव्यस्य अभिध्यायेदित्यभिध्यायेत् तस्य नाम गृह्णीयात् तत् एव अस्य सर्वं वृङ्क्ते घृतवन्तमिति घृतवन्तं कुलायिनं राजः पोषं सहस्रिणं वेदः ददातु वाजिनम् इति आह प्रेति सहस्रं पशून् आप्नोति एति अस्य प्रजायामिति प्राजाया वाजी जायते यः एवं वेद दर्शपूर्णमासयोरुभयतो देवाश्वासुरेत आः प्रजापतिर्मिथुनेनाप्नोत्यष्टौ च ध्रुवां वै ऋच्यमानां यज्ञः अन्विति ऋच्यते यज्ञं यजमानः यजमानं प्रजा इति प्राजाः ध्रुवाम् आप्यायमानामित्याप्यायमाना यज्ञः अनु एति प्यायते यज्ञं यजमानः यजमानं प्रजा इति प्राजाः एति प्यायता ध्रुवा घृतेन इति आह ध्रुवाम् एव एति प्याययति ताम् आप्यायमानामित्याप्यायमानां यज्ञः अनु एति प्यायते यज्ञं यजमानः यजमानं प्रजा इति प्राजाः
प्रजापते रिति प्रजापते विभानिति विभान नामा लोकः तस्मिन् त्वा आदधामि सहायजमानेन इति आहा अयम् वै प्रजापते रिति प्रजापते विभानिति विभान नामा लोकः तस्मिन् एव एनम् दधाति सहायजमानेन ऋच्यते इव वै एतत् यत् यजते यत् यजमान भागमिति यजमान भागम् प्राश्न्यातीति प्राश्न्याति आत्मानम् एव प्रीणाति एतावान् वै यज्ञः यावान् यजमान भाग इति यजमान भागः यज्ञः यजमानः यत् यजमान भागमिति यजमान भागम् प्राश्न्यातीति प्राश्न्याति यज्ञे एव यज्ञम् प्रतीति स्थापयति एतत् वै सूयवसमिति सूयवसम् सोदकमिति स उदकम् यत् बर्हिः च आपः च एतत् यजमानस्य आयतनमित्यायतनम् यत् वेदिः यत् पूर्णपात्रमिति पूर्णपात्रम् अन्तर्वेदीत्यन्तः वेदि निनयतीति निनयति स्वे एव आयतन इत्यायतने सूयवसमिति सूयवसम् सोदकमिति स उदकम् कुरुते सत् असि सत् मे ए भूयाः इति आह आपः वै यज्ञः आपः अमृतम् यज्ञम् एव अमृतम् आत्मन् धत्ते सर्वाणि वै भूतानि व्रतम् उपयन्तमित्युपायन्तम् अनु उपेति यन्ति प्राच्या दिशि देवाः ऋत्विजः मार्जयन्ताम् इति आह एषः वै दर्शपूर्णमासयोरिति दर्श पूर्णमासयोः अवभृथ इत्यवभृथः यानि एव एनम् भूतानि व्रतम् उपयन्तमित्युपायन्तम् अनुपयन्तीत्यनु उपयन्ति तैः एव सः अवभृथमित्यवभृथम् अवेति एति विष्णुमुख इति विष्णुमुखः वै देवाः छन्दोभिरिति छन्दः भिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति अजयन् यत् विष्णुक्रमाणिति विष्णुक्रमान् क्रमते विष्णुः एव भूत्वा यजमानः छन्दोभिरिति छन्दः भिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति जयति विष्णोः क्रमः असि यानि एव एनम् भूतानि व्रतम् उपयन्तमित्युपायन्तम् अनुपयन्तीत्यनु उपयन्ति तैः एव सः अवभृथमित्यवभृथम् अवेति एति विष्णुमुख इति विष्णुमुखाः वै देवाः छन्दोभिरिति छन्दः भिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति अजयन् यत् विष्णुक्रमाणिति विष्णुक्रमान् क्रमते विष्णुः एव भूत्वा यजमानः छन्दोभिरिति छन्दः भिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति जयति विष्णोः क्रमः असि अभिमातिहेत्यभिमातिः इति आह गायत्री वै पृथिवी त्रैष्टुभम् अन्तरिक्षम् जागति द्यौः आनुष्टुभिरित्यानुस्तुभिः दिशः छन्दोभिरिति छन्दः भिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति जयति यजमानेनेति चैतदवभृथो दिशः सप्त च
अगन्म सुबह सुबह अगन्म इति आह सुवर्गमिति सुबहागम एव लोकम एति संदृश इति संदृशः ते ए मा छिद्धि यत् ते ए तपः तस्मै इते ए मा एति वृक्षि इति आह यथा यजुरिति यथा यजुः एव एतत् सुभूरिति सुभूः असि श्रेष्ठः रश्मीनाम् आयुर्धा इत्यायुः धाः असि आयुः मे एधेहि इति आह आशिषमित्या आशिषम् एव एता एति शास्ते ए प्रेति वै एषः अस्मात् लोकात् च्यवते एयः विष्णुक्रमाणिति विष्णुक्रमान् क्रमते सुवर्गायेति सुभागाय हि लोकाय विष्णुक्रमा इति विष्णुक्रमाः क्रम्यन्ते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः तु वै विष्णुक्रमाणिति विष्णुक्रमान् क्रमेतायः इमान् लोकान् भ्रातृव्यस्य संविद्येति संविद्या पुनः इमं लोकं प्रत्यवरोहेदिति प्रति अवरोहेत् इति एषः वै अस्य लोकस्य प्रत्यवरोह इति प्रति अवरोहः यत् आह इदम् अहम् अमुं भ्रातृव्यम् आभ्यः दिग्भ्य इति दिग्भ्यः अस्यै दिवः इति इमान् एव लोकान् भ्रातृव्यस्य संविद्येति संविद्या पुनः इमं लोकं प्रत्यवरोहतीति प्रति अवरोहति समिति ज्योतिषा अभूवम् इति आह अस्मिन् एव लोके प्रतीति तिष्ठति ऐन्द्री आवृतमित्या आवृतम् अन्वावर्त इत्यनु आवर्ते इति आह असौ वै आदित्यः इन्द्रः तस्य एव आवृतमित्या आवृतम् अन्विति पर्यावर्तत इति परि आवर्तते दक्षिणा पर्यावर्तत इति परि आवर्तते स्वम् एव वीर्यम् अन्विति पर्यावर्तत इति परि आवर्तते तस्मात् दक्षिणः अर्धः आत्मनः वीर्यावत्तर इति वीर्यावत्तरः अथो इति आदित्यस्य एव आवृतमित्या आवृतम् अन्विति पर्यावर्तत इति परि आवर्तते समिति अहम् प्रजयेति प्राजया समिति मया प्रजयति प्राजा इति आह आशिषमित्या आशिषम् एव एता एति शास्ते ए समिद्ध इति सम् इद्धः अग्ने ए मे ए दीदिः समेद्धेति सम् एद्धा ते ए अग्ने ए दीद्यासम् इति आह यथा यजुरिति यथा यजुः एव एतत् वसुमानिति वसुमान् यज्ञः वसीयान् भूयासम् इति आह आशिषमित्या आशिषम् एव एता एति शास्ते ए बहु वै गार्हपत्यस्येति गार्हपत्यस्य अन्ते ए मिश्रम् इवाचर्यते ए आग्निपावमानीभ्यामित्या अग्निपावमानीभ्याम् ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् सङ्कल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभात् सम्भान् ज्योतिष्माग्स्तेजस्वानातपग्स्तपन्नभि तपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः Ha ha ha!
एताम एति शास्ते समिद्ध इति समिद्ध अग्ने एमे एदीदिहि समेद्धेति सम एद्धते अग्ने एदीद्या सम इति आह यथा यजुरिति यथा यजुः एवा एतत् वसुमानिति वसुमान यज्ञः वसीयान भूयासम इति आह आशिषमित्या आशिषम एवा एता एति शास्ते ए बहु वै गार्हपत्यस्येति गार्हपत्यस्य अन्ते ए मिश्रम इव चर्यते ए आग्निपावमानीभ्यामित्या आग्निपावमानीभ्याम् गार्हपत्यमिति गार्हपत्यम् उपेति तिष्ठते ए पुनाति एव अग्निम् पुनीते आत्मानम् द्वाभ्याम् प्रतिष्ठित्या इति प्रतिस्थित्यै ए अग्ने ए गृहपत इति गृहपते ए इति आह यथा यजुरिति यथा यजुः एव एतत् शतम् हिमा आह इति आह शतम् त्वा आहे मन्तान् इन्धिशीया इति वाव एतत् आह पुत्रस्य नाम गृह्णाति अन्नादमित्यन्ना अदम् एव एनम् करोति ताम् आशिषमित्या आशिषम् एति शासे एतन्तवे ज्योतिष्पतिम् इति ब्रूयात् यस्य पुत्रः अजातः स्यात् तेजस्वी एव अस्य ब्रह्मवर्चसीति ब्रह्मवर्चसी पुत्रः जायते ए ताम् आशिषमित्या आशिषम् एति शासे ए अमुष्मै ज्योतिष्पतिम् इति ब्रूयात् यस्य पुत्रः जातः स्यात् तेजः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति यः वै यज्ञं प्रयुज्येति प्रयुज्य न विमुञ्चतीति विमुञ्चति अप्रतिष्ठान इत्यप्रतिस्थानः वै सः भवति कः त्वा आयुनक्ति सः त्वा आयुनक्तु इति आह प्रजापतिरिति प्रजापतिः वै कः प्रजापतिनेति प्रजापतिना आ एव एनम् युनक्ति प्रजापतिनेति प्रजापतिना आ वीति मुञ्चति प्रतिष्ठित्या इति प्रतिस्थित्यै ईश्वरं वै व्रतम् अभिसृष्टमित्यभिसृष्टम् प्रदः इति प्रदः अग्ने ए व्रतपत इति व्रतपते ए व्रतम् अचारिषम् इति आह व्रतम् एव ओम यो दीक्षामति रेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणादीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा అవధరించగదయ్య అన్ని రసములు నీవు దివురుచు నవ్వే నీరే తేనె మోవి రసము అవధరించగదయ్య అన్ని రసములు నీవు దివురుచు నవ్వే నీరే प्रसीद प्रसीद
प्रियं वेंकटेश प्रयच्छ प्रयच्छ।